सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वंदे वाल्मीकि कोकिलं। नमस्कारः, स्वागतम्। अद्य मन्ये अन्तिम कक्षा वर्तते। यतोहि गतकक्षायामेव अस्माभिः शततमश्लोकः पठितः आसीत्। तस्य श्लोकस्य सम्बन्धी अभ्यासः चतुस्सप्ततितमः अभ्यासः अवशेषः वर्तते, शेषः वर्तते। एतम् अभ्यासं कृत्वा वयं संक्षेपरामायणं नाम 100 श्लोकान् समाप्य श्लोकसमाप्तिं गच्छामः। 100 श्लोकैः तत्र रामायण समग्रा रामायणकथा अस्माभिः ज्ञाता वर्तते इति मन्ये। अतीव सुंदर रूपेण तत्र संक्षिप्त रामायणम् अस्माभिः पठितं 100 श्लोकेषु, 100 श्लोकैः अथवा। अद्य तु केवलम् एकः एव अभ्यासः शिष्टः वर्तते। तस्य अभ्यासस्य संख्या चतुस्सप्ततितमः अभ्यासः। अस्मिन् अभ्यासे मन्ये षडंशाः सन्ति। यथा वयं पूर्व अभ्यासेषु अपि दृष्टवन्तः, प्रायः प्रत्येकम् अभ्यासं तत्र षडंशाः भवन्ति। तथैव अस्मिन् अभ्यासे अपि षडंशाः दृश्यन्ते, सन्ति एव। अन्तिम अभ्यासे अंशे षष्ठांशे अत्र प्रदत्तान् शब्दान् प्रयुज्य कतिचन वाक्यान् पञ्चमः तत्र अंशः अस्ति। बालकाण्डस्थां संक्षिप्तां रामायणीं कथां सरलसंस्कृतभाषया 10 वाक्येषु लिखत इति कश्चन किञ्चित् निर्देशं तत्र दत्तमस्ति, निर्देशः दत्तः अस्ति। तमपि वयं पूरयित्वा पूर्णतां गच्छामः। पठनस्य पूर्णतां, संक्षेपरामायणस्य पूर्णताम्। अनन्तरम् आगामिनी कक्षायां नूतनं पुस्तकं प्रारप्स्यते। श्रीमद्भगवद्गीता संग्रहः इति तस्य पुस्तकस्य तत्र शीर्षकमस्ति। रामायणानन्तरं गीता संग्रहं, भगवद्गीता संग्रहः इति 12 अध्यायात् प्रारभते तत् पुस्तकं। तस्मिन् पुस्तके तत्र प्रथम अध्यायः, द्वितीय अध्यायः एवं नास्ति, 12 अध्यायतः तत्र श्लोकाः दत्ताः सन्ति गीतातः। तं पुस्तकं स्वीकृत्य वयं पठिष्यामः, अभ्यासानपि करिष्यामः। Okay friends, we are coming to the end of this Sankshepa Ramayana today, having studied 100 poems and done various exercises based on them. Today we are left with the exercise number 74, which has 6 parts in it. 5th part asks you to write some 10 sentences on your own. I have designed some 10 sentences. You may also develop your own. Here we start. Srinivas, समानार्थकं शब्दं लिखता. You can show also द्विजः प्रथमांशः ब्राह्मणः इति तत्र शब्दः दत्तः अस्ति. ख वाक् इति अस्ति. समान synonyms have to be written. So what is given? वाक्, वाणी, भाषा. You can show them now. Like वाक् is equal to, synonyms are Vani, Bhasha. Rushabhatvam. What is given? Vak, Patutvam. This is there. This Shabda
अयं शब्दः पुस्तके एव दत्तः अस्ति। भूमिपतित्वं नृपत्वम् इति। पुनः वणिक् इति शब्दस्य पर्याय शब्दाः वैश्यः व्यापारी इति शब्दद्वयं तत्र वैश्यः इति कश्चन शब्दः, व्यापारी इति अन्यः शब्दः। वणिक् शब्दस्य पर्याय शब्दौ महत्त्वम् इति शब्दस्य श्रेष्ठत्वम् इति। एवम् अत्र षण्णां शब्दानाम्, अत्र दत्तानां षण्णां शब्दानां पर्याय शब्दान् वयं दृष्टवन्तः। द्वितीयांशः अस्मिन् श्लोके कस्मिन् लकारे तिङन्तप्रयोगः अस्ति, तस्य लकारस्य च श्लोकातिरिक्तानि 5 उदाहरणानि लिखत इति। अस्यापि मया टिप्पणी कृता। द्वितीयांशस्य गम् इति अहं स्वीकृतवान्, गम् धातुं स्वीकृतवान्। यदि गम् धातुः स्वीक्रियते तर्हि so what is he asking? What lakara is used? Tinganta is used in the sloka. Generally it is ashirling. अंतिमे श्लोके तत्र आशीर्लिङ्ग तस्य प्रयोगः दृश्यते। अतः तादृश 5 क्रियापदानि तत्र प्रयुज्य वाक्यनिर्माणं क्रियतामिति निर्देशः अस्ति। अतः गम् इति स्वीकृतवान् अहं। गम्यात् प्रथमपुरुषे गम्यात् गम्यास्तां गम्यासुः इति भवति। Third person is important, as I told you. We need not go to all details. So gam, gamyat, gamyastam, gamyasuhu. Similarly, buddha, buddhyat, buddhyastam, buddhyasuhu. Drushya, if you take drusyat, drusyastam, drusyasuhu. Lika, likhyat, likhyastam, likhyasuhu. Nrut, nrutyat, nrutyatam, nrutyasuhu. एवं गम धातुम् आधारीकृत्य सर्वाणि अपि तत्र रूपाणि द्रष्टव्यानि। तृतीयांशः त्वप्रत्ययान्तं शब्दं तल् प्रत्ययान्ते परिवर्तयेत। परिवर्तनं करणीयमस्ति। अत्र प्रथमपदमस्ति त्वप्रत्ययस्य, तस्य तल् प्रत्ययान्ते परिवर्तनं करणीयम्। ऋषभत्वम् इति अस्य पुस्तके एव दत्तमस्ति, ऋषभता इति। महत्वम् इत्यस्य महता इति भवति। महता इति तल् प्रत्ययः। एवमेव पण्यफलत्वं, पण्यफलता। भूमिपतित्वं, भूमिपतिता। सज्जनत्वं, सज्जनता। चपलत्वं, चपलता। एवं रूपेण अत्र दत्तानां सर्वेषां षण्णां तत्र पदानां तल् प्रत्यय योगेन रूपाणि एवं भवन्ति। पुनः एकवारं पठामः। फलत्वं, पण्यफलत्, भूमिपतित्वं, भूमिपतिता। सज्जनत्वं, सज्जनता। चपलत्वं, चपलता। चपलता इति सन्ति। चतुर्थ अंशः शब्दरूपं पूरयेत्। वाक् इति क द्विज इति शब्दस्य तत्र पूर्णं कृतं प्रथमायां। द्विजः, द्विजौ, द्विजाः इति सरलपूरणं। वाक् शब्दस्य द्वितीयायां तत्र पूरणं करणीयम्। वाचम् इति भवति। वाक् वाचौ वाचः इति प्रथमायां, द्वितीयायां वाचं वाचौ वाचः इति भवति। तद् अस्माभिः कृतं। वाचं वाचौ वाचः। यदि पूर्णां विभक्तिं स्मरति चेत् भवान्, यदि कथयितुम् इच्छति चेत् कथयतु। वाचा तृतीयायां वाक्शब्दः कथं भवति? वाचा वाग्भ्यां वाग्भिः। चतुर्थ्यां वाचे वाग्भ्यां वाग्भ्यः। पञ्चम्यां वाचः
वाग्भ्यां वाग्भ्यः षष्ट्यां वाचः वाचोः वाचां षष्ट्यां वाचः वाचो वाचां सप्तम्यां वाचि वाचोः वाक्षु इति रूपाणि भवन्ति। गकारः वणिज् इति दत्तः जकारान्तः वणिजा तृतीयायां वणिजा वणिग्भ्यां वणिग्भिः चतुर्थ्यां वणिजे वणिग्भ्यां वणिग्भ्यः पंचम्यां वणिजः वणिग्भ्यां वणिग्भ्यः सप्तम्यां षष्ट्यां वणिजः वणिजोः वणिजां वणिजां सप्तम्यां वणिजि वणिजोः वणिक्षु वणिक्षु इति भवति। अनन्तरं घ सरलशब्दः अस्ति अकारान्तपुल्लिङ्गशब्दः जनशब्दः। जनशब्दः कथं भवति देवशब्दवत् देवदेवौ। तो जन कस्मिन् कस्यां विभक्तौ चतुर्थ्यां जनाय जनाभ्यां जनेभ्यः। अयं शब्दः तु अत्यन्त सरलः शब्दः यतोहि अकारान्तपुल्लिङ्गशब्दः वर्तते। ञ फल अयं शब्दः अपि अकारान्त नपुंसकलिङ्गशब्दः वर्तते। वनं वने वनानि वत् फलस् फलात् फलाभ्यां फलेभ्यः। यदि पञ्चमी वयं स्मरामः सम्यक् फलं फले फलानि फलं फले फलानि फलेन फलाभ्यां फलैः फलाय फलाभ्यां फलेभ्यः फलात् फलाभ्यां फलेभ्यः इति पञ्चमी। फल फलस्य फलयोः फलानां फले फलयोः फलेषु इति रूपाणि भवन्ति। च शूद्रशब्दः पुनः अकारान्तपुल्लिङ्गशब्दः शूद्र। सो षष्ट्यां षष्ठी शूद्रस्य शूद्रयोः शूद्राणाम् इति रूपाणि भवन्ति तत्र। मया तत्र न उट्टङ्कितानि एतानि पदानि यतोहि अत्यन्तसरलपदानि सन्ति। सरल तत्र विभक्तिः सरला अस्ति इति मया न उट्टङ्कितम्। अनन्तरम् अस्ति पञ्चमः अंशः बालकाण्डस्थां महत्व इस् आल्सो देर्। ओ मया तत् विस्मृतमेव। महत्व इस् गिवेन् ऐ हेव् गिवेन् दट्। च महत्व महत्वे सप्तम्यां महत्वयोः महत्वेषु इति। पुनः महत्वशब्दः अकारान्त नपुंसकलिङ्ग शब्दः। सो फलशब्दवत् वनशब्दवत् भवति। महत्वे फले फलयोः फलेषु वने वनयोः वनेषु वत्। पंचमः अस्ति बालकाण्डस्थां संक्षिप्तां रामायणीं कथां सरलसंस्कृतभाषया दशसु वाक्येषु तत्र लेखनीयम् इति। अस्य दशवाक्यानि मया अत्र लिखितानि सन्ति। प्रथमवाक्य श्रीनिवास पठतु। कः अस्मिन् लोके सर्वैः उत्तमगुणैः सम्पन्नः इति वाल्मीकिना पृष्टः त्रिलोकज्ञः नारदः तं वाल्मीकिं रामकथाम् अकथयत् इति प्रथमवाक्यः। आरम्भे तत्र वाल्मीकिना पृष्टः नारदः नारदः एव वाल्मीकिम् उत्साहयति रामकथां लेखयितुम्। अतः कः अस्मिन् लोके सर्वैः उत्तमगुणैः सम्पन्नः इति वाल्मीकिना पृष्टः त्रिलोकज्ञः नारदः तं वाल्मीकिं रामकथाम् अश्रावयत् अकथयत्। पुनः द्वितीयम् इक्ष्वाकु वंशप्रभवो रामः सर्वैः गुणैः युक्तः जनेषु बहुश्रुतः वर्तते इति। इक्ष्वाकुवंशप्रभवः रामः इक्ष्वाकुवंशे उत्पन्नः रामः सर्वैः उत्तमगुणैः युक्तः जनेषु बहुश्रुतः वर्तते इति नारदेन उक्तम्। तृतीयम् ज्येष्ठ गुणयुक्तम् प्रियं रामं युवराजपदम् आरोपयितुं राजा दशरथः ऐच्छत्। तादृशं ज्येष्ठगुणयुक्तं प्रियं रामं such a wonderful such a Rama who was endowed with all the best qualities, Yuvaraja Padam Aropaitum, to make him the prince, coronate him as the prince, King Dasharatha wanted. Kintu
चतुर्थ वाक्यम कैकेय्या किन्तु कैकेय्या लब्धस्य वरस्य कारणात् स वीरः रामः पितुः दशरथस्य वचननिर्देशात् वनम् अगच्छत्. So this is a kind of test for anybody having read 100 poems, shatam slokan patitva पुनः तत्र संक्षेपेण कथा लेखनीया. आदौ प्रथमतया तत्र संक्षेप रामायण कथा वर्तते. संक्षेपस्य रामायणस्य संक्षिप्त रामायणस्य तत्र पुनः संक्षेपेण लेखनं दशवाक्येषु. कंडीशन वर्तते दशवाक्येषु नियमः. किन्तु कैकेय्या लब्धस्य वरस्य कारणात्, बट ड्यू टू दी वर boon obtained by कैकेयी, स वीरः राम, that valorous Rama, पितुः दशरथस्य वचन निर्देशात्, and with the order of his father Dasharatha, वनम् अगच्छत्. नेक्स्ट रामम् अनुगच्छन्तौ सीता लक्ष्मणश्च अरण्यम् अगच्छताम्. रामम् अनुसरन्तौ, following Rama, Sita and Lakshmana went to the forest. Aranyam agachat, agacchatam, agachan iti sarala lang lakarasya prayogaha. Prathama purushe dvivachanam. Yato hi tatra purushadvayam asti kalu. Sita iti eka, Lakshmana iti. So dvivachana you have to use. Rama, following Rama, Sita and Lakshmana also went to the forest. 6. पंचवट्यां सुखेन निवसितः रामस्य धर्मपत्नीं सीतां लङ्काधिपः रावणः मारीचस्य साहाय्येन अपहृतवान्. वयं जानीमः कथां. पंचवट्यां सुखेन निवसतः रामस्य, when Rama was living happily in the Panchavati, Rama's better half wife Dharmapatni Sita, लंकाधिपः लंकेश्वरः रावणः मारीचस्य साहाय्येन अपहृतः. So Ravana kidnapped Sita, the wife of Rama, who was living happily in the Panchavati area. Next. सीतां मार्गमाणः रामः सुग्रीवमित्रतां प्राप्य तस्य सचिवस्य हनुमतः लङ्कान्वेषणेन सीतायाः उपस्थितिं ज्ञातवान्. सीतां मार्गमाणः रामः, Rama while searching Sita, Sugriva mitratam prapya, having obtained the friendship of Sugriva, tasya sachivasya mantrinaha anjaneyasya hanumataha lankanveshanena, with the search of Lanka by his minister Hanuman, Sitayaha upastitim, presence of Sita, gnatavan. Rama came to know about the presence of Sita with the help of the minister of Sugriva while searching for Sita. Yeah, next, 8th. तदा नलेन निर्मितेन सेतुना समुद्रं तीर्त्वा लङ्कां गत्वा रावणं युद्धे हतवान्. Then Nalena Nirmitena Setuna, with the bridge built by Nala, the engineer, having crossed the ocean, Lankam Gatva, reaching Lanka, Ravanam Yuddhe Hatavan. Rama killed Ravana in the battle, having crossed the ocean by the help of the bridge built by Nala. Anantaram रामः पुष्पविमानेन अयोध्यां प्रत्यगच्छत्. अयोध्यां प्रति अगच्छत् इति यण् सन्धिः. प्रति अगच्छत् प्रत्यगच्छत्. तदनन्तरं रामः पुष्पकविमानेन अयोध्यां प्रति अगच्छत् प्रत्यगच्छत्. Then Rama returned to Ayodhya with the help of the Pushpaka Vimana. अंतिमं वाक्यं. भ्रातृभिः सहितः रामः नन्दिग्रामे जटां त्यक्त्वा सीताम् अनुप्राप्य च अयोध्याराज्यं पुनः प्राप्तवान्. भ्रातृभिः सहितः रामः, Rama accompanied by his brothers like Lakshmana, Bharata and Shatrughna, Nandigrame, in the place called Nandigrama, Jatam Tyaktva, having released his vow of releasing the hair, Sitam Anuprapya, and also with the having
taken Sita also there into along with him. Ayodhya Rajyam Punaha Labdavan, Praptavan Labdavan. He got the kingship of Ayodhya once again. So, Shatashlokeshu ya katha sangshepa rupena prastuta asit ya asmabhihi patita asit etavat paryantam Shatashlokeshu datta katha atra dashavakyeshu करणीयं लेखनीयम् इति कश्चन प्रश्नः आसीत् अंशः सः अंशः अपि अस्माभिः एवं कृतः अस्ति भवन्तः अपि भिन्नरीत्या तत्र दशवाक्यानि निर्मातुं शक्नुवन्ति एव you can also write your own 10 sentences as you please but I have shown you the model like this अन्तिमः तत्र षष्ठांशः अस्ति धातूनां क्रियापदानां वा अत्र प्रदत्तान् शब्दान् प्रयुज्य कतिचन वाक्यानि लिखत इति वाक्यनिर्माणं मया न कृतं तत्र यतोहि इदानीं कुर्मः वयं केवलं तत्र धातुप्रयोगः दर्शितः या यू कैन सी दिस श्रीनिवास व्हाट इज दिस फर्स्ट वन क इन गतौ टू गो लटि व्हाट आर द रूपास यू कैन रीड Yeah. First to read in lat. Eti itaha yanti. Eshi itaha ita. Iti madhyama purushe. Uttama purushe eti itaha ivaha. I'm sorry. Emi ivaha imaha. Emi ivaha. So eti nama gacchati. Itaha nama gacchataha. Dvau purushau gacchataha. Yanti gachanti. पुरुषाः गच्छन्ति पुरुषः एति पुरुषौ इतः पुरुषाः यन्ति इति वाक्य निर्माणं भवितुम् अर्हति रामः वनमेति सीता रामः राम लक्ष्मण सीता च राम सीता राम लक्ष्मण लक्ष्मणाः वनं यन्ति इति वाक्य रूपं भवति त्वं कुत्र एषि वेर आर यू गोइंग युवां कुत्र इतः यूयं कुत्र इथ वेर आर यू गोइंग अहं कुत्र एमि यू क्वेश्चन योरसेल्फ वेर एम आई गोइंग आवां कुत्र इवः वयं कुत्र इमः वेर आर वी गोइंग इति वाक्य निर्माणं भवितुम् अर्हति अस्यैव धातोः श्रीनिवास लृटि इदानीं लृटि पश्यामः भविष्यति काले एष्यति श्वः मम पुत्रः मुम्बईनगरम् एष्यति इति वाक्यं श्वः मम माता ग्रामम् एष्यति परश्वः मम मित्रं विदेशम् एष्यति इति भविष्यति एष्यतः एष्यन्ति इति द्विवचन बहुवचनयोः एष्यसि मध्यम पुरुषे त्वं कदा ग्रामम् एष्यसि नाम त्वं कदा ग्रामं गमिष्यसि इति अर्थः साधारणतया इन धातोः प्रयोगः न दृश्यते एवं व्यवहारे गमिष्यति गमिष्यसि गम धातोः एव वयं प्रयोगं कुर्मः एष्यसि त्वं कदा एष्यसि युवां कदा एष्यतः यूयं कदा एष्यत इति एष्यामि एष्यामि नाम गमिष्यामि इति गम धातोः यदि रूपं स्मर्यते अहम् आगामिनि मासे ग्रामम् एष्यामि इति आवाम् एष्यावः वयम् एष्यामः इति रूपाणि इति वाक्यनिर्माणम् अस्यैव धातोः विधिलिंगि of the same in dhatu if you take in vidiling potential mode as we say potential mode is you can read iyat iyatam iyuhu third person second person iyaha iyatam iyata iyata iyaha iyatam iyata uttama purusha iyam iyava iyama
इयाम इयाव इयाम विधिलिंग धातोः उदाहरणानि पुरुषः बालाः सर्वे विद्यालयं समये ईयुः इति यदि अहं वदामि बालाः सर्वे विद्यालयं समये गच्छेयुः इति गच्छेयुः विधिलिङ्गे त्वं गृहं याः त्वं गृहं गच्छेः विरल साधारणतया वयं न अस्य धातोः प्रयोगः न दृश्यते सो यू कैन switch to ashirling that is still rare iyat iyastam iyayuh what happened sorry iyat iyastam iyayuh iyayuh iyah iyastam iyastam in ashirling it is may he go may that is very iyasva iyasma ईयासम ईयास्व प्रयोगः विरलः अतः अहं न तत्र किमपि वक्तुम् इच्छामि क महत्व रामायणस्य महत्वं त्रिषु कालेषु भविष्यति इति एकम् उत्तमं वाक्यं महत्वं रामायणस्य यतोहि वयं रामायणसम्बन्धि अभ्यासं कुर्मः रामायणस्य महत्वं त्रिषु लोकेषु कालेषु न केवलं कालेषु लोकेषु अपि भविष्यति तत्र रामायण महाग्रन्थे एव तत्र उल्लिखितं वर्तते यावत् स्थास्यन्ति गिरयः सरितस्य महीतले तावत् रामायणकथा लोकेषु प्रचलिष्यति इति एतद् भविष्यवाणी एषा भविष्यवाणी तत्र रामायणे एव अस्ति यावत् कालं स्थास्यन्ति गिरयः सरितश्च नद्यः महीतले भूम्यां तावत् कालपर्यन्तं रामायणकथा लोकेषु जनेषु प्रचलिष्यति प्रसरिष्यति इति यावत् कालपर्यन्तं तत्र गिरयः तिष्ठन्ति नद्यः प्रवहन्ति महाप्रलयं यावत् कालं न आगच्छति तावत् कालपर्यन्तं अस्य महानुभावस्य महापुरुषोत्तमस्य रामस्य कथा लोकेषु जनेषु प्रचलिष्यति इति तत्र उक्तं सो दट् इस् इट् देन् पठत् इति शत्रुप्रत्ययान्त पदं पठत् इति अस्य रामकथां पठन् पुरुषः सर्वसुखसम्पद्भिः युज्यति a man studying the story of Rama will be united, will be endowed with all happiness and comforts. Sukha sampadbhihi yujjati Ramakatham patan purushaha iti. Jana Sarve janaha Ramayanam pathantu anandam anubhavantu cha. Iti vyavaharikam vakyam. Sarve janaha Ramayanam patantu आनंदम अनुभवन्तु च अयम तो अनुभव पूर्वकम वाक्यम श्रीनिवास इदम तो क्षम्यताम इदम तो अनुभव पूर्वकम वाक्यम अस्ति ये जनाः यो यो पुरुषः रामायणं रामायण कथां पठति सो ते ते सर्वेपि अवश्यम आनंदम अनुभवन्ति अस्मिन् अस्य कथने न कोऽपि तत्र संदेहः नास्ति रामायण कथा पठने यावान् आनन्दः भवति वक्तुं न शक्यते महान्तं तत्र आनन्दम् अनुभवितुं शक्यते रामायण कथा पठनेन अतः सर्वेपि जनाः रामायणं पठन्तु आनन्दम् अनुभवन्तु च इति मया अन्तिमवाक्यरूपेण अत्र लिखितमस्ति सो एवं रूपेण अस्माभिः संक्षेप रामायण कथा पूर्णतया पठिता अस्ति भवन्तः सर्वे पठन्तु पाठयन्तु च अस्यां संक्षेप रामायण कथाम् एतां रामायण संक्षेप कथाम् इति आगामिनी कक्षायां श्रीनिवास श्रीमद्भगवद्गीता संग्रह प्रारप्स्यते अस्माभिः रामायणानन्तरम् अन्यत् अस्माकं उद्ग्रन्थः वर्तते अन्यः
महाभारत भारतम् एका कथा रामस्य कथा अन्या कथा अस्ति भरतानां कथा महाभारतकथा तावत्पर्यन्तं तर्हि अत्र वयं स्थापयामः शुभं भूयात्